संस्कृतभाषायाः प्रचारप्रसारार्थं भारतप्रशासनं विविधान् प्रकल्पान् उपक्रमान् च सञ्चालयति। प्रतिराज्यमपि अनेके कार्यक्रमाः आयोज्यन्ते। एतस्मिन्नेव क्रमे संस्कृतस्य अध्ययनम् अथ व्यापकप्रचाराय गुजरातराज्य संस्कृत बोर्ड इत्यनेन गुजरातराज्यस्य राजधान्यां गान्धीनगरे संस्कृतविमर्शः इति नाम्ना कार्यक्रमः अनतिचिरम् एव आयोजितः। कार्यक्रमस्य एतस्य अध्यक्षतां गुजरात राज्य संस्कृत बोर्ड इत्यस्य अध्यक्षः हिमांजय पालीवालः अकरोत्। संस्कृतविदुषां शिक्षाविदां च उपस्थितौ एषा संगोष्ठी सफलतया आयोजितं गता। एतस्मिन् कार्यक्रमे संस्कृतभाषायाः महत्त्वं, संस्कृतस्य व्यावहारिकोपयोगम् अथ भारतीयसंस्कृत्याम् एतस्याः अद्वितीयं योगदानमालक्ष्य विशिष्टा चर्चा समभवत्। गुजरात राज्य संस्कृत बोर्ड इत्यस्याः परिषदः परिसरस्थितस्य वटवृक्षस्य अधः भाषारूपी संस्कृत वटवृक्षरक्षणपरः एषः कार्यक्रमः समाजायत इति विशेषः अवधानयोग्यः च।